उपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। सन्त्वा सञ्चामि यजुषा प्रजामायुर्धनं च बृहस्पति प्रसूतो यजमान इह मारिषत। आज्यमसि सत्यमसि सत्यस्याध्यक्षमसि हविरसि वैश्वानरं वैश्वदेवमुद्भूतशुष्मगुं सत्यौजाः सहोऽसि सहमानमसि सहस्वाराति सहस्वाराति यतः सहस्ववृतनाः सहस्ववृतं यतः। सहस्रवीर्यमसि तन्वाजिन्वाचस्याज्यमसि सत्यस्य सत्यमसि सत्यायुरसि सत्यशुष्ममसि सत्येन त्वाभिधारयामि। तस्य ते भक्षीयपञ्चानान् त्वा वातानां यन्त्राय धर्त्राय गृह्णामि पञ्चानान् त्वर्तूनां यन्त्राय धर्त्राय गृह्णामि पञ्चानान् त्वा दिशां यन्त्राय धर्त्राय गृह्णामि पञ्चानान् त्वा पञ्चजनानां यन्त्राय धर्त्राय गृह्णामि चरोस्त्वा पञ्चबिलस्य यन्त्राय धर्त्राय गृह्णामि ब्रह्मणस्त्वा तेजसे यन्त्राय धर्त्राय गृह्णामि क्षत्रस्य त्वौजसे यन्त्राय धर्त्राय गृह्णामि विषे त्वा यन्त्राय धर्त्राय गृह्णामि सुवीर्याय त्वा गृह्णामि सुप्रजास्वाय त्वा गृह्णामि रायस्पोषाय त्वा गृह्णामि ब्रह्मवर्चसाय त्वा गृह्णामि भूरस्माकं हविर्देवानामाशिषो यजमानस्य देवानां त्वा देवताभ्यो गृह्णामि कामाय त्वा गृह्णामि। ध्रुवो हगुं स जातेषु भूया सन्धिरश्चेत्तावसुविग्रो हगुं स जातेषु भूया समुग्रश्चेत्तावसुविदविभूरस्य विभूरहगुं स जातेषु भूया समभिभूश्चेत्तावसुविद्युनज्मि त्वा ब्रह्मणा दैव्येन हव्यायास्मै ओढवे जातवेदः। धानास्त्वा सुप्रजसः सुवीराज्योग्जीवेम बलिहृतो वयन्ते। यं मे अग्ने अस्य यज्ञस्य ऋष्याद्यद्वा स्कन्दादाज्यस्योत विष्णो तेन हन्मि सपत्नं धर्मराजमयनं दधामि निरृत्या उपस्थे। भूर्भुवः सुवर्क्षुष्मो अग्ने यजमानायै निशुष्मो अभिलासते। अग्ने देवेत्थमन्विद्धमन्द्रजिह्वामर्तस्य देहोदर्मूर्धन्नाजिकर्मिरायस्पोषाय सुप्रजाय सुवीर्याय मनोऽसि प्राजापत्यं मनसा मा भूतेनाभिषवागस्यैन्द्रे सपत्नक्षयणे वाचा मेन्द्रियेणाभिषवसन्तमृतूनां प्रीणामि समाप्रीतः प्रीणातु ग्रीष्ममृतूनां प्रीणामि समाप्रीतः प्रीणातु वर्षा ऋतूनां प्रीणामि तामा प्रीता प्रीणन्तु शरदमृतूनां प्रीणामि सामा प्रीता प्रीणातु हेमन्तशिशिरा ऋतूनां प्रीणामि तौमा प्रीतौ प्रीणीतामग्निशोमयोरहं देवयज्ञया चक्षुष्मान् भूयासमग्नेरहं देवयज्ञया अन्नादो भूयासन्दब्धिरस्य लब्धो भूयासममुन्दभेयमग्निशोमयोरहं देवयज्ञया वृत्रः। भूयासमिन्द्राग्नियोरहं देवयज्जयेन्द्रियाभ्यन्नादो भूयासमिन्द्रस्याहं देवयज्जयेन्द्रियाभि भूयासं महेन्द्रस्याहं देवयज्जया देवानं महिमानं गमेयमग्ने सृष्टकृतोऽहं देवयज्जयायुष्मान् यज्ञेन प्रतिष्ठां गमेयम्। अग्निर्माधुरिष्टात्पातु सपिता कृशपुंसाद्यो मेऽन्ति दूरे रातीयति तमेतेन जेषकुं स्वरूपवर्षवर्ण एहीमान् भद्रां दुर्यागुम् अभ्येहि मामनुव्रतान्युशीर्षाणि मृड्भमिडहेर्यरित एहि सरस्वते हिरन्तिरसि रमतिरसि सूदर्यसि जुष्टे जुष्टिन्ते श्रेयोपभूतौ भवन्ते श्रेयसा मे सत्याशीरस्य यज्ञस्य भूयादरेण तामनसा तच्छगेयं यज्ञो दिवगुं रोहतु यज्ञो दिवं गच्छतु यो देवयानः पन्थास्तेन यज्ञो देवागुम् अप्येत्वस्मास्विन्द्र इन्द्रियं दधात्वस्मान्द्राय उत यज्ञाः सचन्तामस्मासु सन्त्वाशिषः सा न प्रिया सुप्ततोर्मघोनीष्टिरसि जुषस्वनो जुष्टानोऽसि जुष्टिन्दे गमेयं मनो ज्योतिर्जुषतामाज्यं विच्छिन्न यज्ञगुं समिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवाभिहमाजयन्ताम् ब्रह्मबिन्वस्वदतो मे माक्षाय कुर्वतो मे मोपदसत् प्रजापतेर्भागोऽस्यूर्जस्वान् वयस्वान् प्राणापानो मे पाहि समानौ व्यानो मे पाह्युदानौ व्यानो मे पाह्यक्षितोऽस्य क्षित्यै त्वा मामे क्षेष्ठामुद्रामुष्मिन् लोके परहिषोऽहं देवयज्जया प्रजावान् भूयासन्नराशकुंसस्याहं देवयज्जया पशुमान् भूयासमग्ने स्पृष्टकृतोऽहं देवयज्जयायुष्मान् यज्ञेन प्रतिष्ठां गमेयमग्नेरहमुज्यति मनोज्येष सोमस्याहमुज्यति मनोज्येषमग्नेरहमुज्यति मनोज्येषमग्ने सोमयोरहमुज्यति मनोज्येषमिन्द्राग्नियोरहमुज्यति मनोज्येषमिन्द्रस्याहमुज्यति मनोज्येषं महेन्द्रस्याहमुज्यति मनोज्येषमग्ने स्पृष्टकृतोऽहमुज्यति मनोज्येषं वाजस्य मा प्रसवेनो द्राभेणोदग्रभीत अथा सपत्नाकुम् इन्द्रो मे निग्राभेणाधराकुम् अकः उद्ग्राभञ्च निग्राभञ्च ब्रह्मदेवा अवेवृधन्। अथा सपत्नानिन्द्राग्ने मे विशोचेनाव्यस्यताम् एमात्मन्नाशिषो दोहकामा इन्द्रवन्तो वनामहे दुक्षेमहे प्रजामिषम् रोहितेन त्वाग्निर्देवतां गमयतु हरिभ्यां त्वेन्द्रो देवतां गमयत्वेतशेन त्वा सूर्यो देवतां गमयतु विते मुञ्चामि रशनाविरश्मीनवियोक्रायाणि परिचर्तनानि धत्तादस्मा सुद्रविणं यच्च भद्रं प्रणो ब्रूताद्भागधां देवतासु विष्णोशय्योरहं देवयज्जया यज्ञेन प्रतिष्ठां गमेयं सोमस्याहं देवयज्जया सुरेतारेतो दिशि यत्त्वष्टुरहं देवयज्जया पशूनां रूपं पुषेयं देवानां पत्नीरग्निर्गृहपतिर्यज्ञस्य मिथुनं तयोरहं देवयज्जया मिथुनेन प्रभूयासं वेदोऽसि विद्यरसि विधेयकर्मासि करुणमसि क्रियासगुं सनिरसि सनिरासि सनेयं कृतवन्दङ्गुलायनकं रायकोशकं दर्शिणं वेदो ददातु वाजिनम्। आप्यायतां कृतेन यज्ञे यज्ञं प्रतिदेवयद्भ्यः सूर्याया ऊर्ध्वोदित्या उपस्थ पुरुधारा पृथिवी यज्ञे अस्मिन् प्रजापतेर्विभान्नाम लोकस्तस्मै कस्मा। सह यजमानेन सदसि सन्मे भूयाः सर्वमसि सर्वं मे भूयाः पूर्णमसि पूर्णं मे भूयाः अक्षितमसि मामे प्राच्यां दिशि देवा ऋत्विजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां प्रतीच्यां दिशि ग्रहाः पशवो मार्जयन्तां दिश्यापओषधयो वनस्पतयो मार्जयन्तामूर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तां विष्णोक्रमोऽस्य विमातिहा गायत्रेण छन्दसा पृथिवीमनुविक्रमे निर्भक्तयं विष्णो विष्णोक्रमोऽस्य विशस्तिहा त्रैष्टुभेन छन्दसान्तरिक्षमनुविक्रमे निर्भक्तस्य यन् विष्णो विष्णोक्रमोऽस्य रातीयतो हन्ता जागतेन छन्दसा दिवमनुविक्रमे निर्भक्तस्य यन् विष्णो विष्णोक्रमोऽस्य शत्रो यतो हन्तानुष्टुभेन छन्दसा दिशोऽनुविक्रमे निर्भक्तस्य यन् विष्णः अगन्म सुवः सुवरगन्म सन्दृशस्ते मा चित्स्रियत्ते तपस्तस्मै ते मा वृक्षसुभोरसि श्रेष्ठो रश्मीनामायुर्धा अस्यायुर्मे देहि वर्चोदा असि वर्चो मयि देहीदमहममं द्राद्रव्यमाभ्यो दिव्योऽस्ये दिवोऽस्मादन्तरिक्षादस्य पृथिव्या अस्मान्नाद्यान्निर्भजामि निर्भक्तस्य यन् विश्व संज्योतिषा भुवमयेन्द्रे मावृतमन्वावर्ते समहं प्रजया सम्मया प्रजा समहगुं रायस्पोषेण सम्मया रायस्पोषः समिद्धो अग्ने मे दीदिहि समेद्धा ते अग्ने दीद्या संवसुमान यज्ञोऽवसीयान् भूया समग्न आयोगं शिववस आसुवोर्चमिषञ्चनः तारे बाधस्वदुच्छुना अग्ने पवस्वस्वपा अस्मे वर्चस्व वीर्यम् दधत्पोषकं रयिं मयि अग्ने गृहपते सुगृहपतिरहन्वया गृहपतिना भूया सगुं सगृहपतिर्मया त्वं गृहपतिना भूया शतं हिमास्तामाशिषमाशासे तन्तवे ज्योतिष्मतीं तामाशिषमाशासे मुष्मै ज्योतिष्मतीं कस्त्वायुनक्ति सत्त्वा विमुञ्चत्वग्ने व्रतपते व्रतमचारिषन्तदशकन्तन्मे यज्ञापभूवस आपभूवस प्रजज्ञे सवावृधे स देवानामधिपतिर्बभूवसो अस्माकम् अधिपतीं करोतु वयः कस्यामपतयोरयीणाम् गोमागुम् अग्ने विमागुम् अश्वे यज्ञो ध्रुवत्सखा सदमिदः प्रमृष्यः किरावागुम् एषो असुरप्रजावान् दीर्घो रयः क्रतुवद्नः सभावान् यथा वे समृतसोमा एवं वा एते समृतयज्ञा यत्तर्षपूर्णमासौ कस्य वाह देवा यज्ञमागच्छन्ति कस्य वा न बहूनां यजमानानां यो वै देवताः पूर्वः परिगृह्णाति स एनाश्वो भूते यदत एतद्वै देवानामायतनय्यराहवनीयोऽन्तराग्रे पशूनाङ्गारहवत्यो मनुष्याणामन्वाहार्यभजनः पितॄणामग्निं गृह्णाति स्व एवायतने देवताः परिगृह्णाति ताश्वो भूते यजते व्रतेन वै मेऽर्थोऽग्निर्व्रतपतिर्ब्राह्मणो व्रतभृद्व्रतमुपैष्यन् ब्रूयादग्ने व्रतपते व्रतं चरिष्यामीत्यग्निर्वै देवानां व्रतपतिस्तस्मा एव प्रतिप्रोच्च व्रतमालभते बर्हिषा पूर्णमासे व्रतमुपैति वत्सैरमावास्याया एतद्धेतयो रायतनमुपस्तीर्यः पूर्वश्चाग्निरपरश्चेत्याहुर्मनुष्या इन्वा उपस्तीर्णमिच्छन्ति। गच्छन्ति किमु देवायेषान्नवावसानवपास्मिञ्छ्वो यक्षमाणे देवता वसन्ति य एवं विद्वानग्निमुपस्पृणाति यजमानेन ग्राम्याश्च पशवो वरुद्ध्यारण्याश्चेत्याहुर्यद्ग्राम्यानुपवसति तेन ग्राम्यानवरुन्धे यदारण्यस्याश्नाति तेनारण्यान् यदनाश्वानुपवसे पितृदेवत्यस्यादारण्यस्याश्नातीन्द्रियं वा आरण्यमिन्द्रियमेवात्मन्धत्ते यदनाश्वानुपवसे क्षोधकस्याद्यदश्नीयात् रुद्रोऽस्य पशूनभिमन्येतापोष्णाति तन्नेवाशितन्नेवाहशतन्नक्षोधको भवति नास्य रुद्रः पशूनभिमन्यते वज्रो वै यज्ञः क्षुत्खलु वै मनुष्यस्य भ्रातृव्यो यदनाश्वानुपवसति वज्रेणैव साक्षात् क्षुधं भ्रातृव्यं हन्ति। यो वै श्रद्धामनारभ्य यज्ञेन यजतेनास्येष्टाय श्रद्धदते वः प्रणयति श्रद्धापश्रद्धामेवारभ्य यज्ञेन यजत उभयेस्येव मनुष्या इष्टाय श्रद्धदते तदाहुरति वा एतावर्त्यन्नेदञ्जति वाचं मनो वा वैतानातिनेदन्तीति मनसा प्रणयतीयं वै मनो नयैवैना प्रणयत्यस्कन्नः विर्भवति य एवं वेद यज्ञायुधानि संभरति यज्ञो वै यज्ञायुधानि यज्ञमेव तत्संभरति यदेकमेककं संभरेत् पितृदेवत्यानि स्युर्यत्सह सर्वाणि मानुषाणि द्वे द्वे संभरति याजानुवाक्ययोरेव रूपं करोत्यथो मिथुनमेव यो वेदश यज्ञायुधानि वेदमुखतोऽस्य यज्ञः कल्पतेऽस्यश्च कपालानि चाग्निहोत्रहवणी च शूर्पञ्च कृष्णाजिनं च सम्याचोलोकलं च मुसलं च दृशश्चोबला चैतानि वै दश यज्ञायुधानि य एवं वेदमुखतोऽस्य यज्ञः कल्पते यो वै देवेभ्यः प्रतिप्रोच्छ यज्ञेन यजते जुषन्ते हव्यगुं हविर्निरुक्यमाणमभिमन्त्रयेताग्निगुं होतारमिहतगुं होत इति देवेभ्य एव प्रतिप्रोच्छ यज्ञेन यजते जुषन्ते देवा हव्यमेष वै यज्ञस्य ग्रहो गृहीत्वैव यज्ञेन यजते तदुदित्वा वाचं यच्छति यज्ञस्य धृत्या मनसा वै प्रजापतिर्यज्ञमतनुत मनसैव तद्यज्ञं तनुते रक्षसा मनन्ववचाराय यो वै यज्ञयोग आगते युङ्क्ते युङ्क्ते युञ्जाने सुखस्वायुनक्ति सत्त्वायुनक्त्वित्याह प्रजापतिर्वैगः प्रजापतिनैवैनैयुनक्ति युङ्क्ते युञ्जानेषु प्रजापतिर्यज्ञानसुरताग्निहोत्रं चाग्निष्टोमं च पौर्णमासीं चोक्थ्यं चामावास्यां चातिरात्रं च तानुदमिमेत यावदग्निहोत्रमासीत् तावानग्निष्टोमो यावती पौर्णमासी तावानुक्षो यावत्यमावास्या तावानतिरात्रो य एवं विद्वानग्निहोत्रं ज्योति यावदग्निष्टोमेन पाप्नोति तावदुपाप्नोति य एवं विद्वान् पौर्णमासी यजते यावदुक्थेनोपाप्नोति तावदुपाप्नोति य एवं विद्वानमावास्या यजते यावदतिरात्रेणोपाप्नोति तावदुपाप्नोति परमेष्ठिनो वा एष यज्ञोऽग्र आसीत् तेन स परमां काष्ठामगच्छत्तेन प्रजापतिं धनवासाय यत्तेन प्रजापतिः परमां काष्ठामगच्छत्तेनेन्द्रं निरवासाय यत्तेनेन्द्रः परमां काष्ठामगच्छत्तेनाग्निशोमौ निरवासाय यत्तेनाग्निशोमौ परमां काष्ठामगच्छत्। तेन यज्ञेन यजते प्रप्रजया पशुभिर्मिथुनैर्जायते द्वादशमासाः संवत्सरो द्वादशद्वन्द्वानि दर्शपूर्णमासयोस्तानि संवाद्यानीत्याहुर्वत्सञ्चोपावसुजद्दुःखाचार्यश्रयद्यवजहन्ति दृषदौ च समाहन्तधि च वपते कपालाधिशोपरधारि पुरोडाशञ्चाधिश्रयत्याज्यन्तस्तम्भयजुश्च हरत्यभिच गृह्णाति वेदिञ्च परिगृह्णाति पत्नीञ्च सन्नह्यति प्रोक्षणीष्टा साधयत्याज्यञ्चैतानि वै द्वादशद्वन्द्वानि दर्शपूर्णमासयोस्तानि य एवगुं संवाद्य यजते प्रजातेनैव यज्ञेन यजते प्रप्रजया पशुभिर्मिथुनैर्जायते। ध्रुवाहगुं स जातेषु भूया समित्याह ध्रुवानेवैनान् कुरुत उग्रोहगुं स जातेषु भूया समित्याह प्रतिवादिन एवैनान् कुरुते विभोरस्य विभोरहगुं स जातेषु भूया समित्याह य एवैनं प्रत्युत्पिबेते तमुपास्ते युनश्मित्वा ब्रह्मणा दैव्येनेत्याहैषवा अग्नेर्योगस्येनैवैनैयुनक्ति यज्ञस्य वै समृद्धेन देवाः सुवर्गं लोकमायन यज्ञस्य व्यर्थेनासुरान् पराभावयनयन्मे अग्ने अस्य यज्ञस्य निश्चारित्याह यज्ञस्य समृद्धेन यजमानः सुवर्गं लोकमेति यज्ञस्य व्यर्थेन भ्रातृभ्यान् पराभावयत्यग्निहोत्रमेताभिर्जारते विरुपसादये यज्ञमुखं वा अग्निहोत्रं ब्रह्मैताभ्याहृदयो यज्ञमुख एव ब्रह्म कुरुते संवत्सरे पर्यागत एताभिरेवोपसादये ब्रह्मणैवोभयतः संवत्सरं प्रगृह्णादर्शपूर्णमासौ चातुर्मास्यान्यालभमान एताभिर्व्याहृतेर्हवीगस्यासादयेत्यज्ञमुखं वे दर्शपूर्णमासौ चातुर्मास्यानि ब्रह्मैताभ्याहृदयो यज्ञमुख एव ब्रह्म कुरुते संवत्सरे पर्यागत एताभिरेवासादये ब्रह्मणैवोभयतः संवत्सरं परिगृह्णाति यद्वै यज्ञस्य साम्ना क्रियते राष्ट्रे यज्ञस्याशीर्गच्छति यदृचा विषये यज्ञस्याशीर्गच्छत्यथ ब्राह्मणो नाशीर्केण यज्ञेन यजते सामिधेनेरनुवक्ष्यन्नेताव्यारते पुरस्तात् ब्रह्मैव प्रतिपदं कुरुते तथा ब्राह्मणः साशीर्केण यज्ञेन यजते यं कामयेत यजमानं भ्रातृव्यमस्य यज्ञस्याशीर्गच्छेति तस्यैताव्यारते पुरोनुवाक्यायां दध्यात् भ्रातृव्यदेवत्या वै पुरोनुवाक्या भ्रातृव्यमेवास्य यज्ञस्याशीर्गच्छति यान् कामयेत यजमानान् समावत्येनान् यज्ञस्याशीर्गच्छेति तेषामेताभ्यारतेः पुरोनुवाक्यायार्थ्याय पुरस्तादेकायाज्याया अर्थर्च एकान् तथैनान् समावये यज्ञस्याशीर्गच्छति यथा वै पर्जन्यः समृष्टं वर्षत्येवै यज्ञो यजमानाय वर्षति स्थलयोदकं परिगृह्णन्त्याशिषा यज्ञयजमानः परिगृह्णाति मनोऽसि प्राजापत्यं मनसा मा भूतेन विषेत्याह मनो वै प्राजापत्यं प्राजापत्यो यज्ञो मन एव यज्ञमात्मन् दत्ते वागस्यैन्द्रियपद्मश्रयणे वाचा मे द्वयेणाभिषेत्याहैन्द्रिये वै वाग्वाचमेवैन्द्रियमात्मन् दत्ते यो वै। 17 प्रजापतिं यज्ञमन्वायत्तं वेद प्रतियज्ञेन तिष्ठति न यज्ञाग्रगुंसत आश्रावयेति चतुरक्षरमस्तु श्रौषणिति चतुरक्षरं यजेति द्व्यक्षरं ये यजामहैति पञ्चाक्षरं द्व्यक्षरो वषट्कार एष वै 17 प्रजापतिर्यज्ञमन्वायत्तो य एवं वेद प्रतियज्ञेन तिष्ठति न यज्ञाग्रगुंसते यो वै यज्ञस्य प्रायणं प्रतिष्ठामुदयनं वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सक्कस्ताश्रावयास्तु श्रौषट्यजये यजामहे वषट्कार एतद्वै यज्ञस्य प्रायणमेषा प्रतिष्ठेतदुदयनं य एवं वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सक्कस्तां गच्छति यो वै सूनृता एतोऽहं वेद दुह एवैना यज्ञो वै सूनृताश्रावयेत्येवैनामह्वरस्वश्रौषडित्युपावासाग्रजेत्युदने शीत्ये यजामह इत्युपासदद्वषट्कारेण लोक्येष वै सूनृता एतोऽहो य एवं वेद दुह एवैना देवा वै सत्रमासततेषां दिशो दस्यन्त एतामार्द्रां पुरोवाचमजनयन्नस्तु श्रौषडित्यभ्रकं समप्लावयन यजेति विद्युतमजनयनयेजामह इति प्रावर्षयन्नभ्यस्तनयन् वषट्कारेण ततो वैतेभ्यो दिशः प्राप्यायन्त य एवं वेद प्रास्मै दिशः जायन्ते प्रजापतिं त्वो वेद प्रजापतिस्त्वं वेदयं प्रजापतिर्वेद स पुण्यो भवत्येष वै छन्दस्य प्रजापतिराश्रावयास्तु श्रौषट्यजये यजामहे वषट्कारो य एवं वेद पुण्यो भवति वसन्तमृतूनां प्रीणामीत्याहर्तवो वै प्रयाजा ऋतूनेव प्रीणाति तेऽस्मै प्रीता यथा पूर्वं कल्पन्ते कल्पन्ते स्म ऋतवो य एवं वेदाग्ने सोमयोरहं देव यज्जया चक्षुष्मान् भूयासमित्याहाग्ने सोमाभ्यां वै यज्ञश्चक्षुष्मान् ताभ्यामेव चक्षुरात्मन्धत्तेऽग्नेरहं देव यज्जया नालो भूयासमित्याहाग्निर्वै देवानामन्दानस्तेनैवान्नाद्यमात्मन् धत्ते दब्धिरस्य लब्धो भूयासममुन्दरे यमित्याहैतया वै लब्ध्या देवासुरानलप्नुवन्तयैव भ्रातृव्यन्दप्नोत्यग्ने सोमयोरहं देव यज्जया वृत्रः भूयासमित्याहाग्ने सोमाभ्यां वा पुत्रमहन्ताभ्यामेव भ्रातृव्यग्रस्तृणद इन्द्राग्नियोरहं देव यज्जयेन्द्रियाभ्यन्नादो भूयासमित्याहेन्द्रियाभ्येवान्नादो भवतीन्द्रस्याहं देव यज्जयेन्द्रियाभि भूयासमित्याहेन्द्रियाभ्येव भवति महेन्द्रस्याहं देव यज्जया देवानं महिमानं गमेयमित्याह जयमानमेव महिमानं गच्छत्यग्ने स्पष्टकृतोऽहं देव यज्जया युष्मान् यज्ञेन प्रतिष्ठां गणेयमित्याहायुरेवात्मन् धत्ते प्रतियज्ञेन तिष्ठति। इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। इन्द्रं नरो नेमदिता हवन्ते यत्पार्याय नजते धियस्थाः। शूरो नुषाता शवयश्चकार आगोमतिव्रजे गता त्वन्नः। इन्द्रियाणि शतक्रतो या ते जनेषु पञ्चसु इन्द्रतानि त आवृणे। अनुतेदाय मह इन्द्रियाय सत्रा ते विश्वमनुवृत्रहत्ये। अनुक्षत्रमनुसहो यजत्रेन्द्रदेवेभिरनुतेऽनुषह्ये। आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिरहरेर्घश्रुत्तम इन्द्रस्य घर्मो अतिथिः। आमासु पक्ववैरय आसूर्यगोरोयोदिभिः। घर्मन्न सामन्तवता शक्तिभिर्जुष्टं गिरः इन्द्रविद्गाथिनो बृहरिन्द्रमर्केभिरर्किणः इन्द्रं वाणीरमूषता गायन्ति त्वा गायत्रिणोऽर्चन्तर्कमर्किणः ब्रह्माणस्त्वा शतक्रतमुद्वपुंशमिव येमिरे अगुम्भोमुचे प्रभरे मामनीषामोषिष्ठरावन्ने सुमतिं गृणानाः इदमिन्द्रप्रतिहव्यं गृभाय सत्याः सन्तु यजमानस्य कामाः विवेशयन्माधिषणा जजानस्तवै पुरापार्यालिन्दमन्नः अगुंहसो यत्र पेपरत्यधानो नावे वयान्तमुभये हवन्ते प्रसम्राजं प्रथममध्वराणामकुम्भोमुदं वृषभं यज्ञानाम् अपान्नपादमश्विना हयन्तमस्मिन् नर इन्द्रियं धत्तमोजः विन इन्द्रमृधो जहि नीचायच्छपृतन्यतः अधस्पदन्तमें कृधियो अस्माकम् अभिलासते इन्द्रक्षत्रमभिवाममोजो जायता वृषभचर्षणीनाम् अपानुदो जनममित्रयन्तमरुं देवेभ्यो अकृणोर्लोकम् मृगो न भीमः कुचलो गिरिष्ठाः परावत आजगामापरस्याः सृगुंसकुंसाय पविमिन्द्रजिग्मं विशत्रून्दाढिविमृगोऽनुदस्व विशत्रून्विमृगोऽनुदविवृत्रस्य हनूरुजा विमन्युमिन्द्रभामितो मित्रस्याभिलासतः तातारमिन्द्रमवितारमिन्द्रगुं हवे हवे स्वहगुं शूरमिन्द्रम् हुवेन शक्रं पुरुहूतमिन्द्रग्रस्वस्ति नो मघवाधात्विन्द्रः माते अस्यागुं सहसा वन्परिष्टा मघाय भूमहरिवः परादै त्रायस्वनो वृकेभिर्वरोधेस्तव प्रियासः सूर्यस्याम अनवस्ते रथमश्वाय दक्षन्वष्टा वज्रं पुरुहूतज्ज्वलन्तम् ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन्नः ये हन्तवा वृष्णे यत्ते वृषणो अर्कमर्चानिन्दग्रावाणो अदितिः सरोषाः अनश्वासो ये पवयो रथा इन्द्रेषिता अभ्यवर्तन्त दस्यून् सन्त्वा सिञ्चामि दस्यून्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। पाकयज्ञं वा अन्वाहिताग्नेः पशव उपतिष्ठन्त खलु वै पाकयज्ञस्यैषान्तरा प्रयाजानु याजानयजमानस्य लोके बहितातामा क्रियमाणामभिमन्त्रयेत स्वरूपवर्षवर्ण एहीति पशवो वा इडा पशूनेवोपह्वयते यज्ञं वै देवा यज्ञोऽसुरान् अदुहते यज्ञलुब्धाः परापवनयो वै यज्ञस्य लोहं विद्वान् यजतेऽप्यन्यै यजमानो दुहे सा मे सत्याशीरस्य यज्ञस्य भूयारित्याहैष वै यज्ञस्य लोहस्तेनैवैनं दुहे प्रत्ता वै गौर्दुहे प्रत्येणा यजमानाय दुह एते वायायै स्तना इडोपहूतेति वायुर्वत्सो यर्हि होतैडामुपह्वयेत तर्हि यजमानो होतारमीक्षमाणो वायुं मनसा ध्यायेन्मात्रे वत्समुपावसृजति सर्वेण वै यज्ञेन देवाः सुवर्गं लोकमायन्वाकयज्ञेन मनुरश्राम्यत्सेडामनुमुपावर्तत तान् देवासुराव्यह्वयन्त प्रतीचीन् देवाः पराचीसुराः सा देवानुपावर्तत पशवो वै तद्देवानभृजत पशवोऽसुरान् च हुर्यं कामयेता पशुः स्यादिति पराचीं। तस्येडामुपह्वयेत पशुरेव भवति यं कामयेत पशुमान् स्यादिति प्रतीचीं तस्येडामुपह्वयेत पशुमानेव भवति ब्रह्मवादिनो वदन्ति सत्त्वा इडामुपह्वयेत य इडामुपहूयात्मानमिडायामुपह्वयेतेति सा नः प्रिया सुक्रतोर्तिर्मघोनीत्याहेणामेवोपहूयात्मानमिडायामुपह्वयते व्यस्तमिव वा एतद्यज्ञस्य यदिडा सामिं प्राश्नन्ति सामिमार्जयन्त एतत्प्रतिमासुराणा यज्ञो व्यच्छिद्यत ब्रह्मणा देवाः समदधुर्बृहस्पतिस्तनुताभिमन्न इत्याह ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैव यज्ञगुं सन्दधाति विच्छिन्नै यज्ञगुं समिमं दधात्वित्याह सन्तत्यै विश्वे देवा इह मादयन्तामित्याह सन्तत्यैव यज्ञं देवेभ्योऽनुदिशति यां वै यज्ञे दक्षिणां ददाति तामस्य पशवो न सङ्क्रामन्ति य एष एकानो पशुर्भावको यजमानेन खलु वै तत्कार्यमित्याहुर्यथा देवत्रा तत्रं कुर्वीतात्मन् पशून् रमयेतेति वृद्धबिन्वस्वेत्याह यज्ञो वै ब्रह्मो यज्ञमेव तन्मह यत्यथो देवत्रैव दत्तं कुरुत आत्मन् पशून् रमयते ददतो मे मा क्षायेत्याहाक्षितिमेवोपैति कुर्वतो मे मोपदसदित्याह भूमानमेवोपैति सर्गश्रवासौ वर्चनसस्तुमिञ्जमौ बोधितिमुवाच यत्सत्रिणागुं होता भूकामिडामुपाह्वथा इति तामुपाह्व इति होवाच या प्राणेन देवान् दाधारव्यानेन मनुष्यानपानेन पितॄनिति चिनत्ति सा न चिनत्ति इति चिनतीति होवाच शरीरं वा अस्यैतदुपाह्वता इति होवाच गौर्वा अस्यै शरीरं गां वावतौ तत्पर्यवदता या यज्ञे दीयते सा प्राणेन देवान् दाधारयया मनुष्या जीवन्ति सा व्यानेन मनुष्यायां पितृभ्यो घ्नन्ति सा पानेन पितॄन् य एवं वेद पशुमान् भवत्यथ वेदामुपाह्व इति होवाच या प्रजाः प्रभवन्ते प्रत्याभवतीत्यन्नं वा अस्यैतदुपाह्वता इति होवाचौषधयो वा अस्या अन्नमोषधयो वै प्रजाः प्रभवन्ते प्रत्याभवन्ति य एवं वेदान्मादो भवत्यथ वैदामुपाह्व इति होवाच या प्रजाः परा भवन्तेरनुगृह्णादि प्रत्याभवन्तेर्गृह्णादेन प्रतिष्ठां वा अस्यैतदुपाह्वता इति होवाचेयं वा अस्यै प्रतिष्ठेयं वै प्रजाः परा भवन्तेरनुगृह्णादि प्रत्याभवन्तेर्गृह्णादि य एवं वेद प्रत्येव तिष्ठत्यथ वैतामुपाह्व इति होवाच यस्यै निक्रमणे कृतं प्रजाः सञ्जीवन्ते पिबन्तेति छिनत्ति सा न छिनत्ति इति न छिनत्तीति होवाच प्रजनयतीत्येष वा इडामुपाह्वता इति होवाच वृष्टिर्वा इडा वृष्ट्यै वै निक्रमणे कृतं प्रजाः सञ्जीवन्ते पिबन्ति य एवं वेद प्रैव जायते नादो भवति परोक्षं वा अन्ये देवा युज्यन्ते प्रत्यक्षमन्ये यद्यजते य एव देवाः परोक्षमिज्यन्ते तानेव तद्यजति यदन्वाहार्यमाहरत्येते वै देवाः प्रत्यक्षं यद्ब्राह्मणास्तानेव तेन प्रीणात्यथो दक्षिणैवास्यैषातो यज्ञस्यैव चित्रमपि ददाति यद्वै यज्ञस्य क्रूरं यद्विष्टं तदन्वाहार्येणान्वाहरति तदन्वाहार्यस्यान्वाहार्यत्वं देवदूता वा एते यदृत्विः। तेजो यदन्वाहार्यमाहरति देवदूतानेव प्रीणाति प्रजापतिर्देवेभ्यो यज्ञान्व्यादिशत्सरिचानो मन्यत स एतमन्वाहार्यमभक्तमवश्यत्तमात्मन्न दत्त स वा एष प्राजापत्यो यदन्वाहार्यो यस्यैवं विदुषोऽन्वाहार्य आह्रियते साक्षादेव प्रजापतिमृद्भोत्यपरिमितो निरभ्यो परिमितः प्रजापतिः प्रजापतेराप्ते देवा वै यद्यज्ञे कुर्वत तदसुरा अकुर्वत ते देवा एतं प्राजापत्यमन्वाहार्यमपश्यन्तमन्वाहरन्त ततो देवा अभवन् परासुरा यस्यैवं विदुषोऽन्वाहार्य आह्रियते भवत्यात्मना परास्य भ्रातृव्यो भवति यज्ञेन वा इष्टिपक्वेन पूर्ते यस्यैवं विदुषोऽन्वाहार्य आह्रियते सत्त्वे वेष्टा पूर्ते प्रजापतेर्भागोऽसीत्याह प्रजापतिमेव भागधेयेन समर्धयत्यूर्जस्वान् पयस्वानित्याहोर्जमेवास्मिन् पयो ददाति प्राणापानौ मे पाहि समानव्यानौ मे पाहीत्याहाशिषमेवैतामाशास्ते क्षितोऽस्य क्षित्यै वामवेक्षेष्ठा अमुत्रामुष्मिल्लोक इत्याह क्षीयते वा अमुष्मिल्लोकेन्नमितः प्रदानग्रह्यमुष्मिल्लोके प्रजा उपजीवन्ति यदेवमभिमृशत्यक्षितिमेवैरद्गमयति नास्यामुष्मिल्लोकेन्नं क्षीयते परहिषोऽहं देव यज्ञया प्रजावान् भूयासमित्याह बर्हिषा वै प्रजापतिः प्रजा असृजत तेनैव प्रजा सृजते नराशकुंसस्याहं देव यज्ञया पशुमान् भूयासमित्याह नराशकुंसेन वै प्रजापतिः पशून् सृजत तेनैव पशून् सृजतेऽग्ने सृष्टकृतोऽहं देव यज्ञया युष्मान् यज्ञेन प्रतिष्ठाङ्गमेयमित्याहायुरेवात्मन्धत्ते प्रतियज्ञेन दष्टदर्शपूर्णमासयोर्वै देवा उच्यते मनोदलयन् दर्शपूर्णमासाभ्यामसुरानपानन्ताग्नेरहमुच्यते मनोच्येतमित्याह दर्शपूर्णमासयोरेव देवतानां यजमान उच्यते मनोच्चयति दर्शपूर्णमासाभ्यां भ्रातृभ्यानपनुदते वाजपतेभ्यां यो हत्यन्नं वै वाजोन्नमेवावरुन्धे द्वाभ्यां प्रतिष्ठित्यै यो वै यज्ञस्य दोहौ विद्वान् यजत उभयत एव यज्ञं दुहे पुरस्ताच्चैषवान्यो यज्ञस्य दोह इडायामन्यो यर्हि होता यजमानस्य नाम गृह्णीयात् तर्हि ब्रूयादे मा अक्वन्वाशिषो दोहकामा इति सकृस्पृता एव देवता दुहेतो उभयत एव यज्ञं दुहे पुरस्ताच्चोपरिष्टाच्च रोहितेन त्वाग्निर्देवतागमयत्वित्याहैते वै देवाश्वा यजमानः प्रस्तरो यदेते प्रस्तरं प्रहरति देवाश्वैरेव यजमानकं सुवर्गं लोकं गमयति विते मुञ्जाभिरशनाभिरश्मीरित्याहैषवा निर्विमोकस्तेनैवैनं विमुञ्चति विष्णोः देव यज्ञया यज्ञेन प्रतिष्ठाङ्गमेयमित्याह यज्ञो वै विष्णुर्यज्ञ एव ततः प्रतिष्ठति सोमस्याहं देव यज्ञया सुरेतारेतो दिशीयेत्याह सोमो वै रेतोधास्तेनैव रेत आत्मन् धत्ते त्वष्टुरहं देव यज्ञया पशूनां रूपं पुषेयमित्याह त्वष्टा वै पशूनां मिथुनानागुं रूपकृत्तेनैव पशूनागुं रूपमात्मन् धत्ते देवानां पत्नीरग्निर्गृहपतिर्यज्ञस्य मिथुनन्दयोरहं देव यज्ञया यत्नेन प्रभूयासमित्याहैतस्माद्वै मिथुनात् प्रजापतिर्मिथुनेन प्राजायत तस्मादेव यजमानो मिथुनेन प्रजायते वेदोऽसि वित्तरसि विधेयेत्याह वेदेन वै देवा। विन्दन्त तद्वेदस्य वेदत्वं यद्यद्भ्रातृव्यस्याभिध्याये तस्य नाम गृह्णीयात्तदेवास्य सर्वं वृङ्क्ते कृतवन्तं कुलायन गौरायस्पोषकं सहस्रिणं वेदो ददातु वाचनमित्याह प्रसहस्रं पशूनाप्नोत्यास्य प्रजाया वाजे जायते य एवं वेद ध्रुवां वैरिच्यमाना यज्ञो न रिच्यते यज्ञे यजमानो यजमानं प्रजा ध्रुवामाप्यायमाना यज्ञोन्वाप्यायते यज्ञे यजमानो यजमानं प्रजा आप्यायतान् ध्रुवा कृतेनेत्याह ध्रुवामेवाप्याययति तामाप्यायमाना यज्ञोन्वाप्यायते यज्ञे यजमानो यजमानं प्रजा प्रजापतेर्विभान्नाम लोकस्तस्मिग्रस्वाददामि स यजमानेनेत्याहायं वै प्रजापतेर्विभान्नाम लोकस्तस्मिन्नेवैनं दधाति सह यजमानेन रिच्यत इव वा एतद्यज्जते यद्यजमानभागं प्राश्नात्मानमेव प्रीणात्येतावान् वै यज्ञो यावान् यजमानभागो यज्ञो यजमानो यद्यजमानभागं प्राश्नाय यज्ञ एव यज्ञं प्रतिष्ठापयत्येतद्वै सूयवसपुंसोदकं यद्बर्हिश्चापश्चैतद्यजमानस्यायतनं यद्वेजर्यत्पूर्णभागमन्तर्वेदि निनयति स्व एवायतने सूयवसपुंसोदकं कुरुते सदसि सन्मे भूया इत्याहापो वै यज्ञापो मृदै यज्ञमेवामृतमात्मन्धत्ते सर्वाणि वै भूतानि व्रतमुपयन्तमनोपयन्ति प्राच्यान् दिशि देवार्विरो मार्जयन्तामित्याहैष वैदर्शपूर्णमासयोरवभृतो यान्येवैनं भूतानि व्रतमुपयन्तमनोपयन्ति तैरेव सहावभृतमुपैति विष्णुमुखा वै देवाश्छन्दोभिरिमान् लोकाननपजय्यमभ्यजयन यद्विष्णुक्रमान् क्रमते विष्णुरेव भूत्वा यजमानश्छन्दोभिरिमान् लोकाननपजय्यमभिजयति विष्णोः क्रमोऽस्य विमातेत्याह गायत्री वै पृथिवी त्रैष्टुभमन्तरिक्षं जागति द्यौरानुष्टुभेर्षश्छन्दोभिरेवेमान् लोकान् यथा पूर्वमभिजयति अगन्मसुवः सुवर्गमेव लोकमेति सन्दृशस्ते मा चित्स्यत्ते तपस्तस्मै ते मा वृक्षेत्याह यथा यजुरेवैतत्सुभोरति श्रेष्ठो रश्मीनामायुर्धा अस्यायुर्मे देहीत्याहाशिरमेवैरामाशास्ते प्रवाहेषोऽस्मान् लोकाच्चवते यो विष्णुक्रमान् क्रमते सुवर्गाय हि लोकाय विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिनो वदन्ति सत्त्वे विष्णुक्रमान् क्रमेत य इमान् लोकान् भ्रातृव्यस्य संविद्य पुनरिमं लोकं प्रत्यवरोहेदित्येष वा अस्य लोकस्य प्रत्यवरोहो यदा हेदमहममं भ्रातृभ्योरिभ्योऽस्य दिव इतीमानेव लोकान् भ्रातृव्यस्य संविद्य पुनरिमं लोकं प्रत्यवरोहति संज्योतिषा भूपमित्याहास्मिन्नेव लोके प्रतिष्ठत्येन्द्रेवावृतमन्वावर्त इत्याहासौ वा आदित्य इन्द्रस्तस्यैवावृतमनुपर्यावर्तते लक्षणा पर्यावर्तते स्वमेव वीर्यमनुपर्यावर्तते तस्मात् दक्षिणोऽर्थ आत्मनो वीर्यावत्तरोऽथो आदित्यस्यैवावृतमनुपर्यावर्तते समहं प्रजया संमया प्रजेत्याहाशिषमेवैतामाशास्ते समिद्धो अग्ने मे दीदिः समेधाते अग्ने दीद्या समित्याह यथा यजुरेवैतत्वसुमान् यज्ञोऽवसीयान् भूया समित्याहाशिषमेवैतामाशास्ते बहुवैकारः पत्यस्यान्ते मिश्रमिव चर्यत आग्निपावमानी भ्राङ्गारः पत्यमुपतिष्ठते पुनात्येवाग्निं पुनीत आत्मानन्वाभ्यां। प्रतिष्ठित्या अग्ने गृहपद इत्याह यथा यजुरेवैतच्छतकुं हिमा इत्याह सदन्ता हे पन्तानिन्दिशेयेति वा वैतदाह पुत्रस्य नाम गृह्णात्यन्तादमेवैनं करोति तामाशिषमाशासे दन्तवे ज्योतिष्मतीमिति ब्रूयात्यस्य पुत्रो जातस्यात्तेजस्वेवास्य ब्रह्मवर्चसे पुत्रो जायते तामाशिषमाशासे मुष्मै ज्योतिष्मतीमिति ब्रूयात्यस्य पुत्रो जातस्यात्तेज एवास्मिन् ब्रह्मवर्चसं ददाति यो वै यज्ञं प्रयुज्य न विमुञ्चत्य प्रतिष्ठानो वै समपत् कस्मायुनक्ति सत्त्वा विमुञ्चत्वित्याह प्रजापतिर्वैक प्रजापतिनैवैनयुनक्ति प्रजापतिना विमुञ्चति प्रतिष्ठित्या ईश्वरं वै व्रतमविसृष्टं व्रतहोग्नेर्व्रतमजे व्रतमजायमित्याह व्रतमेव विसृजते शान्त्या अप्रदाहाय परायज्ञे पुनर्यो वै यज्ञस्य पुनरालम्भं विद्वान् यजते तमभिनिवर्तते यज्ञो बभूव स बभूवेत्याहैष वै यज्ञस्य पुनरालम्भस्येनैवैनं पुनरालभतेन मरुद्भाव एतस्य विराज्य आहिताग्निः सन्नसवः पशवः खलु वै ब्राह्मणस्य सभेष्वा प्राणुद्रम्य ब्रूयात्त्वमागुम् अग्ने विमागुम् अश्वे यज्ञ इत्यवसभागुम् वृन्धे प्रसहस्रम् पशूनाप्नोत्यास्य प्रजायां वाजे जायते। देवसवितः प्रसवयज्ञम् प्रसवयज्ञपतिम् भगाय दिव्यो गन्धर्वः एतपोकेतन्नः पुनातवाचस्पतिर्वाचमध्यस्वदातिनः इन्द्रस्य वज्रस्य वात्रघ्नस्तयायम् वृत्रम् वध्यात् वाजस्य न प्रसवे मातरम् महेमदितिर्नाम वचसा करामहे यस्यामिदं विश्वं भुवनमाविवेश तस्यान्नो देवः सविता धर्मसा विशता अप्स्वन्तरमृतमप्सुभेषजमपामुत प्रशस्तिष्वश्वा भवथ वाजिनः वायुर्वा त्वामनर्वा त्वा गन्धर्वाः सप्तविंशतिः ते अग्रे अश्वमायुञ्जन्ते अस्मिन् जवमादधुः अपान्नपादाशुहे मनय ऊर्म्यः ककुत्मान् प्रतोर्वाचसातमस्तेनायं वाजगुंसेत विष्णोक्रमोऽसि विष्णोक्रान्तमसि विष्णोर्विक्रान्तमस्यङ्कौ न्यङ्कावभितो रथं वाताक्रमसञ्चरन्तौ दूरे हेन्द्रियावान् पतत्रेतेनोऽग्नयः पप्रयः पारयन्तु देवस्याः पुंसविदप्रसवे बृहस्पतिना वाजजिता वाजञ्जेषं देवस्याः पुंसविदः प्रसवे बृहस्पतिना वाजजिता वर्षिष्ठन्नागुं रहेयमिन्द्राय वाचं वदतेन्द्रं वाजं जापयतेन्द्रो वाचमजयित अश्वाजनि वाजनि वाजेषु वाजिनी पत्यश्वान् समत्सु वाजया अर्वासि सप्तिरसि वाज्यसि वाजिनो वाजं धावत मरुतां प्रसवेदयत वियोजनामिले भवध्वनस्कप्नीरकाष्ठां गच्छत वाजे वाजेवत वाजिनो नो धनेषु विप्रा अमृतार्तज्ञाः अस्य मध्वः पिबतमादयध्वं तृप्तायात पथिभिर्देवयानैः ते नो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु वाजिनः मितद्रवः सहस्रसा मेधसा तासनिःश्रवः महो ये रत्नगुं समितेषु जप्रिरेषन्नो भवन्तु वाजिनो हवेषु देवताता मितद्रवः स्वर्गाः जम्भयन्तो हिमृगुं रक्षागुं ससने यस्मद्यवन्नमीवाः। एतस्य वाजे क्षिपणिन्वरण्यति ग्रीवायां बद्धो अभिकक्ष आसने क्रतुन्दधिक्रानुसन्तवे त्वत्पथामङ्कारस्यन्वापने फणदा उतस्मास्य द्रवतस्त्वरण्यतः पर्णन्नवेरनुवादि प्रगर्धिनः शेनस्य भद्रजतो अङ्कसम्परिदधिक्रावण्णः सहोर्जापरित्रतः आमावाजस्य प्रसवो जगम्यादाद्या वा पृथिवी विश्वशम्भो आमागन्तां पितरा मातरा च मा सोमो अमृतत्वाय गम्यात् वाजिनो वाजजितो वाजकं सरिष्यन्तो वाजञ्जेष्यन्तो बृहस्पतेर्भागमवजिघ्रत वाजिनो वाजजितो वाजकं ससृवागुंसो वाजञ्जिगिवागुंसो बृहस्पतेर्भागेन मृड्वमियं वस्सा सत्या सन्धा भूद्यामिन्द्रेण समदध्वमजीजिपदवनस्पतय इन्द्रं वाचं विमुच्यध्वम् क्षत्रस्योर्बलक्षत्रस्य यो निरसिजाय एहि सुवोरोहावरोहावयो प्रसवश्च बीजश्च क्रतश्च सुवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां विश्वोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां सुवर्देवागम् अगन्मामृता अभूम प्रजापते प्रजा अभूम समहं प्रजया सम्मया प्रजा समहं राजस्पोषेण सम्मया राजस्पोषोन्नायत्वा वाजायत्वा वाजनित्याये त्वामृतमसि पुष्टिरसि प्रजननमसि वाजस्येवं प्रसवस्सु शुभे अग्रे सोमकुं राजा नमोषधीष्वप्सु तास्मभ्यं वरमतेर्भवन्तु वयगुं राष्ट्रेणाग्र्याम पुरोहिताः वाजस्येदं प्रसव आपभूवे मा च विश्वा भुवनानि सर्वतः स विराजं पर्येण प्रजानन् प्रजां पुष्टिं वर्धयमानो अस्मे वाजस्येमां प्रसवश्च श्रिये दिवमिमा च विश्वा भुवनानि सम्राट् अदित्सन्दन्दापयतु प्रजानन्दयं च नः सर्ववीरान् नियच्छतु अग्ने अच्छावदेहन प्रतिनः सुमना भव प्रणो यच्छ भुवस्पते असि नस्त्वम् प्रणो यच्छत्पर्यमा प्रभगः बृहस्पतिः प्रदेवा प्रोतसूनुता प्रवाग्देवी ददातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनम् सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् देवस्य त्वादभितः प्रसवेऽश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यागुं सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्ने स्वासाम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पते स्वासाम्राज्येनाभिषिञ्चामि अग्निरेकाक्षरेण वाचमुदयदश्विनौ द्यक्षरेण प्राणापानामुदयतां विष्णुस्त्र्यक्षरेण त्रीन् लोकानुदयत् सोमश्चतुरक्षरेण। चतुष्पदः पशूनुदजयत्पूषा पञ्चाक्षरेण पङ्क्तिमुदजयत्खाता षडक्षरेण षडृतूनुदजयन्मरुतः सप्ताक्षरेण सप्तपदागुंशक्वरीमुदजयन् बृहस्पतिरष्टाक्षरेण गायत्रीमुदजयन्मित्रो नवाक्षरेण त्रिवृतगस्त्वामुदजयद्वरुणो दशाक्षरेण विराजमुदजयदिन्द्र एकादशाक्षरेण दृष्टुममुदजयद्विश्वे देवा द्वादशाक्षरेण जगतीमुदजयन् वसवस्त्रयोदशाक्षरेण त्रयोदशग्रस्त्वामुदजयन् रुद्राश्चतुर्दशाक्षरेण चतुर्दशग्रस्त्वामुदजयन्नादित्याः पञ्चदशाक्षरेण पञ्चदशग्रस्त्वामुदजयन्नदितिः षोडशाक्षरेण षोडशग्रस्त्वामुदजयत् सप्तदशाक्षरेण सप्तदशग्रस्त्वामुदजयत् उपयामृहेतोऽसि दृशदं त्वा दृशदं भुवनसदमिन्द्राय जुष्टं गृह्णाम्येष ते योनिरिन्द्राय त्वोपयामगृहीतोऽस्य दृशदं त्वा कृतसदं योपसदमिन्द्राय जुष्टं गृह्णाम्येष ते योनिरिन्द्राय त्वोपयामगृहीतोऽसि पृथिविसदं त्वान्तरिक्षसदं नाकसदमिन्द्राय जुष्टं गृह्णाम्येष ते योनिरिन्द्राय त्वा ये ग्रहाः पञ्चजनेनायेषाः त्रिस्रः परमयाः दैव्यः कोशः समुब्जितः तेषां विषप्रियाणां विषमोर्जं समग्रभीभेषते योनिरिन्द्राय त्वा अपागुं रसमुद्वयसकुं सूर्यरश्मिगुं समाभृतम् अपागुं रसस्य यो रसस्तं वा गृह्णाम्युत्तममेष ते योनिरिन्द्राय त्वा अया विष्ठा जनयन् कर्वराणि स हि घृणिरुर्वराय गातुः स प्रत्युदयेद्धरुणो मध्वो अग्रस्वायां यत्तनुवा तनोमैरयता उपयामगृहीतोऽसि प्रजापतये त्वारिष्टं गृह्णाम्येष ते योनिः प्रजापतये त्वा अन्वहमासा अन्विद्वनान्यन्वोषधीरनुपर्वदासः अन्वेन्द्रकुं रोदसे वावशाने अन्वापो अजयजायमानम् अनुदेदाय मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहोय क्षत्रेन्द्रदेवेभिरनुते नृषह्ये इन्द्राणीमासुनारिषु सपत्नी महश्रवम् न ह्यस्या अपरञ्जनजलसामरते पतिः नाहमिन्द्राणिरारणसख्युर्वृषाकपेरहृते यस्येदमप्यगुं हविः प्रियं देवेषु गच्छति यो जात एव प्रथमो मनस्वान् देवो देवान् क्रतुना पर्यभूषत यस्य शुष्माद्रोदसी अभ्यसेतान् ब्रह्मणस्य मह्ना स जना स इन्द्रः आते मह इन्द्रोऽत्युग्रसमन्यवो यत्समरन्तसेनाः पदानित्यन्नर्यस्य बाहुवोर्माते मनो विश्वद्यग्विचारीय मानो मर्धीराभरादद्रिदन्वः प्रदाशुषेण तवे भूरियत्ते नव्येष्टे अस्मिन्त उक्थे प्रब्रवाम वयमिन्द्रस्तुवन्तः आतो भरमाकिरे तत्परिष्ठाद्विद्माहि त्वा वसुपतिं वसूनाम् इन्द्रयत्ते माहि नन्दत्रमस्तस्मभ्यन्तद्धर्यश्वप्रयन्धे प्रदातारगुं हवामह इन्द्रमाहविषा वयम् उभायस्तावसना पुनस्वा प्रयच्छ दक्षिणादोदसव्यात् प्रदाता वज्रे वृषभस्तु राशाच्छुष्मे राजावत्रः सोमबाबा अस्मिन् यज्ञे। निषद्याथा भवयजमानाय संयोः इन्द्रः सुत्रामास्ववागुम् अवोभिः समृणीको भवतु विश्ववेदाः बाधतान् द्वेषो अभयं कृणोतु सुवीर्यस्य पतयस्याम तस्य वयगुं समदौ यज्ञयस्यापि भद्रे सौमनसे स्याम स सुत्रामास्ववागुम् इन्द्रो अस्मे आराच्चिद्वेषः सनुतर्ययोतु देवतेर्नः सधमाद इन्द्रे सन्तु विवाजाः क्षुमन्तो याभिर्मदेमा प्रोष्वस्मै पुरोरथमिन्द्राय शूषमर्चता अभिके चिदुलोककृत्सङ्गे समस्ववृत्रः अस्माकं बोधिचोदिता नभन्तामन्यकेषा जागा अधिधन्वसो आकयत्यं धन्वसो। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अनुमत्ते पुरोडाशमष्टाकपालं निर्भवति धेनुर्दक्षिणाये प्रत्यञ्जशम्याय अवशेयन्ते तन्नैरऋतमेककपालं कृष्णं वादः कृष्णदोषं दक्षिणाभिः स्वाहाहुतिञ्जषाण एष ते निरृते भागो भूते हविष्मत्यसि मुञ्चे मम गुंहस स्वाहा नमो य इदं चकारादित्यं चरुन्निर्वपति वरो दक्षिणा वैष्णवमेकादशकपालं वा मनो वहे दक्षिणाग्नि सोमीयमेकादशकपालं हिरण्यं दक्षिणैन्द्रमेकादशकपालं वृषभो वहे दक्षिणाग्नेयमष्टाकपालमैन्दं तद्वृषभो वहे दक्षिणेन्द्राग्नं द्वादशकपालं वैश्वदेवं चरुं प्रथमजो वत्सो दक्षिणा सौम्यकश्यामाकं चरुं वासो दक्षिणा सरस्वत्ये चरुकं सरस्वते चरुं मिथुनं गावौ दक्षिणा वाग्नेयमष्टाकपालं निर्वपति सौम्यं चरुं सावित्रं द्वादशकपालकं सारस्वतं चरुं पौष्णं चरुं मारुतकं सप्तकपालं वैश्वदेवी मामिक्षान्या वा पृथिव्यमेककपालम् ऐन्द्राग्नमेकादशकपालं मारुते मामिक्षां वारुणे मामिक्षां कायमेककपालं रखास्यानो हवामहे मरुतो यज्ञवाहसः ब्रह्मेण सजोषसः मोषूण इन्द्रपृत्सुदेवास्तुस्मते शुष्मन्नभया महेभ्यस्य मेरुषो यव्या हविष्मतो मरुतो वन्दते गीः यद्ग्रामे यदरण्ये यत्सभायां यदिन्द्रिये यच्छूद्रे यदर्य एनश्च क्रमा वयम् यदेकस्याधिधर्मणि तस्या वयजनमसि स्वाहा अक्रन् कर्म कर्म कृतः सह वाचामयो भुवा देवेभ्यः कर्म कृत्वा सम्प्रेतसुदानवः अग्नयेनीकवते पुरोडाशमष्टाकपालं निर्भवति साकं सूर्येणोद्धता मरुद्धः सान्तपनेभ्यो मध्यन्दिने चरुं मरुद्भ्यो ग्रामेदेभ्यः सर्वासां दुग्धे सायं चरुं पूर्णादर्विपलापतसुपूर्णा पुनरापदा वस्नेव विक्रीणावः इषमूर्जकं शतक्रतो देहि मे ददामि ते निमे देहि निते दधे निहारमिन्निमे हरा निहारं निहरामि ते मरुद्भ्यः क्रीडेभ्यः पुरोडाशकं सप्तकपालं निर्भवति साकगुं सूर्येणोद्यताग्नेयमष्टाकपालं निर्भवति सौम्यं चरुं सावित्रं द्वादशकपालकुं सारस्वतं चरुं पौष्णं चरुमैन्द्रात्ममेकादशकपालमैन्द्रं चरुं वैश्वकर्मणमेककपालम् सोमाय पितृमते पुरोडाशकं षट्कपालं निर्वपति पितृभ्यो बर्हिषद्भ्यो धाना पितृभ्योऽग्निष्वात्तेभ्यो विवाह। इत्थमेतत्ते ततये च त्वामन्वे तत्ते पितामह प्रपितामहये मन्वत्र पितरो यथा भागं मन्दध्वगुंसु सन्दृशन्त्वा वयं मघवन्मन्दिषीमहे प्रणूनं पूर्णबन्धुरस्तुतो यासि वशाकुम् अनो योजान्विन्दते हरे अक्षन्नमे मदन्तह्यवप्रिया अधूषता अस्तोजतस्वभानवो विप्राणविष्ठयामते योजान्विन्दते हरे अक्षन् पितरो मे मदन्त पितरो जेतपन्त पितरो मे मृजन्त पितरः परेण पितरः सोम्या गम्भीरैः पतिभिः पूर्व्यैः अथा पितॄन् सविदत्राम् अपेतयमेन ये सधमादं मदन्ति मनोन्वाहुवामहे नाराशपुंसेन स्तोमेन पितॄणां च मन्मभिः आन एतु मनः पुनः क्रत्वे दक्षाय जीवसे ह्योक्च सूर्यं दृशे पुनर्नः पितरो मनो ददातु दैव्यो जनः जीवं व्रातकुं सजेमहे यदन्तरिक्षं पृथिवीमुदद्यायन्मातरं पितरं वाजेपुंसिमा अग्निर्मातस्मादेन सोगार्हपत्य प्रमुञ्चत दुरितायानि च कृमकरोतु मामनेन सम् प्रतिपुरुषमेककपालान् निर्वपत्येकमजरिक्तं यावन्तो कृत्यास्मस्तेभ्यः कमकरं पशूनाकं शर्मासि शर्म यजमानस्य शर्म मे यच्छेक एव रुद्रो न द्वितीयायतः स आकुस्ते रुद्रपशुं तञ्जुषस्वैषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुषस्व भेषजं गवेश्वाय पुरुषाय भेषजमतो अस्मभ्यं भेषजगुं सभेषजं यथा सति सुगं मेषाय मेषा अवाम्बरुद्रपदिमह्यवदेवं त्र्यम्बकम् यथा दश्रेयसः करद्यथा नो वस्य सः करद्यथा नः पशुमतः करद्यथा नो व्यवसायया त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तञ्जुषस्वतेनावसेन परो मूजवतो दीयवतदः।